ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि
तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ
पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि
तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ
पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि
तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्। ॐ पुष्टिरूप्यै च विद्महे स्वर्णदेव्यै च धीमहि तन्नो धनः प्रचोदयात्।